हरि ओं नमो नमः। भाषायाः उद्गमः विकासश्च। भाषोद्गमसिद्धान्ताः इत्थं वर्तन्ते। दैवीयसिद्धान्तः, सङ्केतसिद्धान्तः, धातुसिद्धान्तः, अनुकरणसिद्धान्तः, आवेशसिद्धान्तः, श्रमध्वनिसिद्धान्तः, इङ्गितसिद्धान्तः, सम्पर्कसिद्धान्तः, समन्वितसिद्धान्तश्च। एतसिद्धान्ताः वस्तुतः अधुना भाषाविज्ञानविषयाः न भवन्ति, यतो हि भाषोत्पत्तेः वैज्ञानिकम् अध्ययनं कर्तुम् अशक्यमस्ति। अतः दर्शनविषयाः एते सिद्धान्ताः मन्यन्ते। फ्रान्स् देशस्य भाषाविज्ञानपरिषदा तु भाषोत्पत्तिविषये चर्चा एव निषिद्धा आसीत्। प्रथमः सिद्धान्तः अस्ति दैवीयसिद्धान्तः। वैदिकसंस्कृतिः अस्य सिद्धान्तस्य प्रतिपादिका वर्तते। दैवीयसिद्धान्ते दैवीं वाचम् अजनयन्त देवास्तां विश्वरूपां पशवो वदन्ति। या देवी सर्वभूतेषु वाणीरूपेण संस्थिता। पुनः वाचः चत्वारः भेदाः परा पश्यन्ति मध्यमा वैखरी शब्दब्रह्मवादः दैवीयसिद्धान्ते अन्तर्भवति। वस्तुतः एतस्य सिद्धान्तस्य अधिगमः विद्वद्भिः सम्यक्तया न कृतः। अत एव एतस्य सिद्धान्तस्य विपरीतं वदन्ति जनाः। अनेके प्रयोगाः कृताः। अकबरस्य प्रयोगः साधुः मन्यते विद्वद्भिः। सः एकं बालकं निर्जनप्रान्ते स्थापितवान्। अनन्तरं तस्य बालकस्य कापि भाषा न आसीत्। सः एकमपि शब्दम् उच्चारयितुम् असमर्थः आसीत्। वस्तुतः अयं प्रयोगः ते अङ्गीकुर्वन्ति यत् सफलः प्रयोगः, परन्तु मम मतौ तु अयं प्रयोगः असमीचीनः एव। यदि एतेन प्रयोगेन दैवीयसिद्धान्तस्य निराकरणं क्रियते चेत् तर्हि वयं तर्कं प्रस्तोतुं शक्नुमः यत् यदि सः बालकः कमपि शब्दं नोक्तवान्, अर्थात् भाषायै समाजः अपेक्षितः, तर्हि आदिमकाले यदा समाजः एव नासीत्, समाजस्य अभावात् भाषायाः अभावः भवेत्। तथा नास्ति। अतः दैवीयसिद्धान्तस्य सम्यक् व्याख्या अपेक्षिता अस्ति। नाम चामस्की प्रभृतयः अन्येपि विद्वांसः भाषोत्पत्तेः आधाररूपेण वदन्ति यत् मनुष्येषु भाषायाः काचित् जन्मजात योग्यता वर्तते, इत्युक्ते भाषिकक्षमता काचित् वर्तते। प्रत्येकं मानवस्य कण्ठे ताल्वादि उच्चारणावयवाः भवन्ति। अतः तैः उच्चारणावयवैः भाषायाः उत्पत्तिः कर्तुं शक्या। वस्तुतः वयं यां यां भाषां पृथक् पृथक् वदामः, हिन्दी, संस्कृतम्, आङ्ग्लम् इत्यादिरूपेण, एतासां भाषाणाम् आधारः मानवस्य जन्मजाता भाषिकक्षमता एव वर्तते। अस्माकं सिद्धान्तस्य पुनः व्याख्या अपेक्षिता वर्तते। अतः सृष्टेः रचनाविषये पश्यामः। आदौ उद्भिजसृष्टिः जाता, स्वेदजसृष्टिः, अण्डजसृष्टिः, जरायुजसृष्टिः। एतासु क्रमः वर्तते कश्चन। अतः पुनः प्रत्येकं सृष्टौ प्रत्येकं प्राणिनः विशेषता द्वयं भवति, जातिगतविशेषता, व्यक्तिगतविशेषता। जरायुजानां जातिगतविशेषताः काश्चन भवन्ति। तत्रैव मानवस्य व्यक्तिगतविशेषता इयं वर्तते यत् सः भाषायाः उत्पत्तिं कर्तुं शक्नोति, भाषायाः निर्माणं कर्तुं शक्नोति। कल्पनाशक्तिः तत्र वर्तते एव। अतः व्यक्तिगतविशेषता कारणेन भाषायाः क्षमता जन्मजाता शक्तिः जने भवति। तस्याः क्षमतायाः उपयोगं कृत्वैव सः ध्वनीनाम् आनुपूर्वीणां क्रमपरिवर्तनं कर्तुं शक्नोति। आनुपूर्वीणां क्रमपरिवर्तनेनैव भाषाः विविधाः भवन्ति। पुनः प्रत्यक्षीकरणस्य योग्यता मानवे वर्तते एव। विशेषरूपेण प्रत्यक्षीकरणयोग्यता वर्तते। अन्येपि पशवः प्रत्यक्षीकरणं कुर्वन्ति, परन्तु ते कदाचित् मूर्तपदार्थानामेव प्रत्यक्षीकरणं कुर्वन्ति। परन्तु मनुष्ये तादृशी योग्यता वर्तते। सः अमूर्तपदार्थानामपि प्रत्यक्षीकरणे समर्थः अस्ति।
पुनः अस्माकं संस्कृतौ तु योगज प्रत्यक्षमपि भवति। योगिनः तु त्रिकालदर्शिनः भवन्ति। यत्र भूत वर्तमान भविष्यकालिकः भेदः भाषायां न भवति तादृशं ज्ञानं योगिजनाः कर्तुम् अर्हन्ति। अतः भाषोत्पत्तेः क्षमता मानवे वास्तविकरूपेण वर्तते एव, जन्मतः वर्तते एव। संकेतसिद्धान्तः निर्णयसिद्धान्तः वा रूसो महोदयेन अयं सिद्धान्तः प्रदत्तः वर्तते। अस्मिन् सिद्धान्ते पूर्वं शरीरसंकेतैः कार्यं कुर्वन्नासीत् मानवः। अनन्तरं शरीरसंकेतैः सह ध्वनेः संयोजनं कृत्वा भाषायाः निर्माणं जातम्। एकस्मै शरीरसंकेताय कः ध्वनिसमुदायः देयः इति सामाजिकम् एकमत्यम् अनन्तरं जातम् इति रूसो महोदयः वदति। अत्रापि दोषः वर्तते, यतोहि शरीरसंकेतेषु सामाजिकम् एकमत्यं विधातुं विमर्शः अपेक्षितः। विमर्शः भाषां विना कर्तुम् अशक्यः एव अस्ति। तृतीयः सिद्धान्तः अस्ति धातुसिद्धान्तः अथवा अनुरणनसिद्धान्तः। प्लेटो, हेस्, स्टान्थाल्, मैक्स् मूलर् एतस्य सिद्धान्तस्य प्रवर्तकाः वर्तन्ते। मैक्स् मूलरः तु अनन्तरम् एतस्य सिद्धान्तस्य विपरीते अभवत्। अस्मिन् सिद्धान्ते प्रत्येकं पदार्थस्य अपरेण पदार्थेन सह संघर्षणेन भिन्नोध्वनिः उत्पद्यते। यथा लौहपात्रे काष्ठदण्डप्रहारः। तस्य गुञ्जनस्य आधारेण मूलधातूनां परिकल्पना मानवेन कृता, परन्तु एतादृशाः शब्दाः अत्यन्तम् अल्पाः वर्तन्ते। अतः अयं सिद्धान्तः तथा विश्वासयोग्यः नास्ति। अनुकरणसिद्धान्तः व्हिट्नी, पाल्, हल्डर् एतस्य सिद्धान्तस्य प्रवर्तकाः अथवा समर्थकाः सन्ति। अस्मिन् सिद्धान्ते आक्षेपः कृतः। मैक्स् मूलर् महोदयः बो थ्योरी इति उक्त्वा अस्य सिद्धान्तस्य उपहासं कृतवान्। अस्मिन् सिद्धान्ते प्राकृतिकध्वनीनां तथा जन्तुध्वनीनाम् अनुकरणं क्रियते आरम्भे, पुनः तेभ्यः ध्वनिभ्यः एव भाषायाः अनन्तरं विकासः भवति। आवेशसिद्धान्तः संवेगानाम् आवेशानां तीव्रतायाः दशायां निष्पन्नो ध्वनिः यः भवति तस्मात् ध्वनेः भाषायाः उत्पत्तिः जाता इति आवेशसिद्धान्तस्य निर्णयः वर्तते। कारुण्यसंवेगस्य तीव्रता भवति तदानीं भू इति ध्वनेः उत्पत्तिः भवति। अनन्तरम् ओह, अहो, अहा, हूँ, क्रोधे हूँ इति ध्वनेः उत्पत्तिः भवति। अतः आवेशे ये ध्वनयः उत्पन्नाः तेभ्यः ध्वनिभ्यः भाषायाः उत्पत्तिः जाता, परन्तु एतादृशाः अपि ध्वनयः न्यूनाः एव सन्ति। कथं तादृश्याः अमूर्तपदार्थ वाचिकायाः भाषायाः जन्म कथं सम्भवम्? श्रमध्वनिसिद्धान्तः न्वारे महोदयः अस्य सिद्धान्तस्य प्रतिपादकः वर्तते। श्रमकाले परिश्रमसमये मानवमुखात् निःसृतो ध्वनिः यथा यः, हैं, श इति एतेभ्यः ध्वनिभ्यः अनन्तरं भाषायाः विकासः अभवत्। परन्तु किं यदा बालकः जन्म आप्नोति तदानीं कः श्रमः तेन विधीयते? किं तस्य मुखात् तदानीं कश्चनपि ध्वनिः न निस्सरति। बालकः जन्मना सहैव रोदनं प्रारभते। इंगितसिद्धान्तः राये, रिचर्ड्, जोहान्सन् प्रभृतयः इंगितसिद्धान्तस्य समर्थकाः वर्तन्ते। जलपानकाले निःसृतस्य ध्वनेः आधारेण पिपासा शब्दस्य कल्पना। वस्तुतः इंगितसिद्धान्तः अपि अनुकरणसिद्धान्तवत् एव वर्तते। मानवेन याः क्रियाः क्रियन्ते तदानीं क्रियाकरणसमये केचन ध्वनयः उत्पद्यन्ते, परन्तु तेभ्यः एव
भाषा उत्पन्ना इति वक्तुं प्रमाणाभावः वर्तते। सम्पर्कसिद्धान्तः जी रेवेज महोदयस्य अयं सिद्धान्तः वर्तते। अन्यमानवैः सह सम्पर्केण ध्वनीनां वैविध्यं भवति। पूर्वं क्रियापदानां निर्माणम् अनन्तरम् अन्यशब्दानां निर्माणं भवति। क्रिया व्यवहाराय आवश्यकी वर्तते, अतः एव क्रियापदानां पूर्वं भवति इति अनुमानेन उक्तं वर्तते। वस्तुतः अन्यमानवैः सह सम्पर्कः भवति एव, परन्तु तदानीं भाषायाः विकासः भवति, भाषासङ्क्रान्तिः भवति, न तु उत्पत्तिः। अतः अयमपि सिद्धान्तः तथा नादरणीयः वर्तते। समन्वितसिद्धान्तः हेनरी स्वीट् महोदयः, तेन 4 सिद्धान्ताः समन्विताः, तेभ्यः 4भ्यः सिद्धान्तेभ्यः भाषायाः उत्पत्तिः प्रदर्शिता अस्ति। अनेक सिद्धान्ताः मिलित्वा भाषोद्गमे कारणम्। अनेक सिद्धान्ताः मिलित्वा कारणं, न तु पृथक् पृथक् सिद्धान्तः भाषोद्गमे कारणम्, अपि तु सर्वेपि सिद्धान्ताः मिलित्वा भाषोद्गमे कारणं सन्ति। हेनरी स्वीट् महोदयेन उक्तम् अनुकरणम्, आवेशः, प्रतीकम्, उपचारः, एते सिद्धान्ताः मिलित्वा भाषोद्गमे कारणम्। अनुकरणविषये तु अस्माभिः उक्तमेव, जन्तूनाम् अथवा प्राकृतिकध्वनीनाम् अनुकरणं कृत्वा भाषायाः उत्पत्तिः। आवेशः संवेगस्य तीव्रतायाम् अवस्थायां ये ध्वनयः मुखात् स्वयमेव निःसृताः भवन्ति तेभ्यः भाषोत्पत्तिः। प्रतीकमाध्यमेन लक्षणाव्यञ्जनाभ्यां स्थूलात् सूक्ष्मं प्रति, अयमपि सिद्धान्तः भाषायाः विकासं प्रदर्शयति, न तु उत्पत्तिम्। वस्तुतः पूर्वं स्थूलपदार्थानां सङ्केतीकरणं क्रियते, अनन्तरं स्थूलात् सूक्ष्मं प्रति गम्यते। बालकस्य योग्यतां पश्यामः चेत् बालकः आरम्भे स्थूलपदार्थावलोकनक्षमतायुतः एव भवति, ततः परं सूक्ष्मं प्रति तस्य प्रतिक्रिया भवति। उपचारः समानाकृतिकपदार्थानां कृते एकस्य ध्वनिसमुदायस्य प्रयोगः उपचारः अपि क्रियते मानवेन, परन्तु उपचारेणैव भाषोद्गमः इति न वक्तुं शक्यः। उपचारः कः? अत्र रूपकालङ्कारस्य प्रयोगः क्रियते। यथा पूर्वं मृगपदं पशु अर्थे आसीत्, अधुना मृगः इति पशुविशेषः हरिणः इत्यर्थः जातः। अनन्तरम् अयमर्थः आगतः, परन्तु आरम्भे तु मृगः नाम पशुः। दूरात् शरीरस्याकृतिं दृष्ट्वा विभिन्नजन्तूनां कृते एकस्य पदस्य एव प्रयोगः। पुनः अधुना पश्यामः चेत् गाय, नीलगाय, नील इति विशेषणपदं युक्तं वर्तते केवलं। गाय सदृशः पशुः एव नीलगायः इति सादृश्याधारेण उपचारात्मकसिद्धान्तेन अन्यपदार्थानां कृते ध्वनिसमुदायस्य प्रदानं जनैः कृतमस्ति, परन्तु अस्य सिद्धान्तस्य अपि तथा आदरं न कुर्वन्ति जनाः, विद्वांसः। भाषाविकासः, भाषायाः उत्पत्तिः यथा कथञ्चिदपि भवतु, वयं तु अङ्गीकुर्मः दैव्योत्पत्तिसिद्धान्तमेव। यतोहि मानवस्य विशिष्टा क्षमता वर्तते, मानवस्य परिकल्पनाशक्तिः वर्तते। सः ये पदार्थाः नैव भवन्ति कदाचित्, तेषां विषये अपि कल्पनां कर्तुं शक्नोति मानवः। यथा आकाशपुष्पं, वन्ध्यापुत्रः, पुनः शशशृङ्गाः इत्यादि उदाहरणानि अस्माकं शास्त्रेषु मिलन्ति एव। भाषाविकासः कथं भवति इति पश्यामः। विभिन्नसमुदायानां परस्परं मेलनेन भाषाणां सङ्क्रमणं भवति। अधुना वयं पश्यामः, एकस्याः भाषायाः, संस्कृतभाषायाः विभिन्नासु भाषासु शब्दाः मिलन्ति, तेन अन्यासां भाषाणामपि विकासः जातः वर्तते। बाह्यसदस्याय भाषाशिक्षणम्। आदौ आक्रमणकारी प्रवृत्तिः मानवसमाजस्य आदिमदशायां परस्परं युद्धरताः आसन् मानवाः। किमर्थं? मूलभूतावश्यकतानां पूर्तये श्वासः, पिपासा, भोजनं,
मूलभूत आवश्यकताः सन्ति। वस्त्रं, कामः, गौणावश्यकताः वर्तन्ते। एतासाम् आवश्यकतानां पूर्तये एकः समुदायः अपरक्षेत्रं प्रति गच्छति। पुनः अकारणमपि गच्छति जीवः, यतोहि संसरतीति संसारः। गतिः मानवस्य अथवा प्रत्येकं प्राणिनः स्वभावः वर्तते। स्वभावकारणात् मानवः अपि गतिं कृतवान्, गमनं कृतवान्। सः एकस्मात् क्षेत्रात् अपरक्षेत्रं प्रति गतवान्। तत्र मूलभूतावश्यकतानां पूर्तये विशिष्टानि साधनानि दृष्टानि। तत्र यः समुदायः आसीत् तेन समुदायेन सह युद्धः अभवत्। युद्धे एकः विजयी समुदायः, एकः पराजितः समुदायः। अधुना विजितपराजितसमुदाययोः भाषासङ्क्रान्तिः भवति, भाषासङ्क्रमणं भवति। पुनः परस्परं भाषाधिगमस्य यत्नः क्रियते। अतः भाषाशिक्षणम् आरब्धं। भाषाशिक्षणेनापि भाषायाः विकासः भवति। साहित्यरचना मानकीकरणं च। मनुष्ये मूलभूतप्रवृत्तयः भवन्ति, संवेगाः भवन्ति। संवेगानाम् अत्यन्तं महत्त्वपूर्णं स्थानं वर्तते। संवेगेषु प्रेम इति संवेगः सृष्टिरचनायै अत्यन्तम् आधारभूत संवेगः वर्तते। यदा प्रकृतिं पश्यति, प्रकृतेः सौन्दर्यं दृष्ट्वा तस्य मस्तिष्के विभिन्नाः भावाः समुत्पद्यन्ते, सः सुखम् अनुभवति। सुखस्य प्रतिपादनं शब्दैः क्रियते अथवा गीतेन सङ्गीतेन वा क्रियते। साहित्यरचनायाः आरम्भः इत्थं भवति। ततः परं साहित्यरचनां दृष्ट्वा, यतोहि तत् साहित्यं स्थायी भवति, भाषायाः अध्ययनाय साहित्यम् आधारभूतं भवति। साहित्ये उपयुक्तां शब्दावलीं दृष्ट्वैव भाषायाः नियमानां निर्माणं कर्तुं शक्यते, मानकीकरणं कर्तुं शक्यते। अतः यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः, स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। यः प्रौढः जनः अस्ति, यः साहित्यरचयिता वर्तते, तस्य सर्वेपि अङ्गीकुर्वन्ति, सः भाषायाः मानकीकरणं करोति। अनन्तरं पदार्थेषु परस्परं भेदाय ध्वनिसमुदाये भेदपरिकल्पनं क्रियते। आरम्भे कदाचित् द्वयोः पदार्थयोः कृते अथवा अनेकपदार्थानां कृते एकस्य ध्वनिसमुदायस्य प्रयोगः कृतः स्यात्, परन्तु अनन्तरं सन्देहे जाते सति एवं चिन्तितं मानवेन यत् कुतो न एतयोः द्वयोः पदार्थयोः कृते भिन्नः ध्वनिसमुदायः स्यात्, येन संशयः न भवेत्। अतः भेदपरिकल्पनार्थं तत्र उपसर्गप्रत्ययानां योजनं कृतं। यथा तद्धितप्रत्ययाः भवन्ति, कृतप्रत्ययाः भवन्ति, तेषां परिकल्पनं एतस्याः एव प्रवृत्तेः कारणात् अभवत् इति मन्यामहे। परिनिष्ठितव्याकरणपरिकल्पनम्। यदा अन्यसमुदायस्य भाषा ज्ञातव्या भवति अथवा समुदायस्य जनाय भाषा पाठनीया भवति, तदानीं नियमानां परिकल्पनं बाह्यसदस्याय भाषाशिक्षणम् इत्यत्र उक्तमेव। परन्तु कालक्रमेण यदा तेषां नियमानां विशिष्टम् अध्ययनं जातं, तदानीं मानवस्य स्वभावः, मदीयाः विचाराः चिरकालं यावत् अक्षुण्णाः भवन्तु इति कामनया सः दृढनियमानां परिकल्पनं करोति। तेन अग्रे तैः नियमैः नवीनायाः भाषायाः अपि निर्माणं क्रियते। पूर्वं भाषाकारणात् नियमनिर्माणं, पूर्वोपस्थितभाषां दृष्ट्वा नियमपरिकल्पनम्, अनन्तरं यदा नियमाः परिकल्पिताः तेषां नियमानाम् आधारेण नवीनानां शब्दानामपि निर्माणं सम्भवं भवति। अतः परिनिष्ठित व्याकरणपरिकल्पनकारणात् भाषायाः विकासः भवति, उत्तरोत्तर संवर्धनं भवति। एवं वयं पश्यामः, संस्कृतभाषासमुदायः उत्तमः समुदायः। तस्य समुदायस्य मूलभूतावश्यकताः पूर्णाः आसन्। अतः एव सः समुदायः कलाक्षेत्रे अथवा बुद्धिवैषद्यक्षेत्रे
तर्कणाक्षेत्रे दर्शनक्षेत्रे आत्मानं नियोजितवान् सः समुदायः। अतः एव यत्र सः समुदायः निवसति स्म एवं वक्तुं शक्नुमः तत्र मूलभूत आवश्यकतानां पूर्तये पर्याप्तानि संसाधनानि आसन्। अतः सः भाषायाम् अपि विशिष्य ध्यानं दत्तवान्, अन्यथा युद्धे एव तस्य समयस्य शक्तेः च दुरुपयोगः भवति स्म। अधुना यदा मानवस्य मूलभूत आवश्यकताः गौणावश्यकताः पूर्णाः तदानीं सः भाषानिर्माणे, भाषादिगमे, साहित्यनिर्माणे प्रकृत्या सह मेलनं कृत्वा प्रकृतिम् आत्मानुकूलं विधातुं प्रयत्नं कृतवान्। प्रकृतेः आत्मानुकूलं विधानमेव विज्ञानमिति वयं द्रष्टुं शक्नुमः। अस्तु, धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्।